परिवार्याधा ररक्षुर्वानरर्षभाः हनुमानङ्गदो नीलः सुषेणः कुमुदो नलः गजो गवाक्षः पनसः सानुप्रस्थो महाहरिः जाम्बवान् वृषभः सुन्दो रम्भः शतबलिस्पृथुः व्यूढानीकाश्च यत्ताश्च द्रुमानादाय सर्वतः वीक्षमाणा दिशः सर्वास्तिर्यगोर्ध्वं च वानराः तृणेष्वपि च चेष्टत्सु राक्षसा इति मेनिरे रावणश्चापि संहृष्टो विसृज्येन्द्रसुतं सुतम् आजुहाव ततः सीता सीता रक्षणे राक्षसीस्तदा राक्षस्यस्त्रिजटा चापि शासनात्तमुपस्थिताः ता उवाच ततो हृष्टो राक्षसी राक्षसाधिपः हताविन्द्रजिताख्याता वैदेह्या रामलक्ष्मणौ पुष्पकं तत्समारोह्य दर्शयध्वं रणे हतौ यदाश्रयादभष्टब्धानेयं मामुपस्तिष्ठते सोऽस्या भर्ता सह भ्रात्रा निहतो रणमूर्धनि निर्विशङ्का निरुद्विग्ना निरपेक्षा च मैथिली मामुपस्थास्यते सीता सर्वाभरणभूषिता अद्य कालवशं प्राप्तं रणे रामं स लक्ष्मणम् अवेक्ष्य विनिवृत्ता सा चान्यां गतिमपश्यति निर्विशङ्का निरुद्विग्ना निरपेक्षा च मैथिली मामुपस्थास्यते सीता सर्वाभरणभूषिता अद्य कालवशं प्राप्तं रणे रामं स लक्ष्मणम् अवेक्ष्य विनिवृत्ता सा चान्यां गतिमपश्यति अनपेक्षा विशालाक्षी मामुपस्थास्यते स्वयं तस्य तद्वचनं श्रुत्वा रावणस्य दुरात्मनः राक्षस्यस्तास्तथेच्छुक्त्वा जग्मुर्वै यत्र पुष्पकम् ततः पुष्पकमादाय राक्षस्यो रावणाज्ञया अशोकवनिकां स्थां तां मैथिलीं समुपानयन् अशोकवनिकास्थां तां मैथिलीं समुपानयन् तामादाय तु राक्षस्यो भर्तृशोकपराजितां सीतामारो